हरिः ओम् श्री गुरुभ्यो नमः। भगवद्गीता षष्ठोऽध्यायः श्लोकं 34। चञ्चलं हि मनः कृष्ण, चञ्चलं हि मनः कृष्ण, प्रमाथि बलवद्दृढम्, प्रमाथि बलवद्दृढम्, तस्याहं निग्रहं मन्ये, तस्याहं निग्रहं मन्ये, वायोरिव सुदुष्करम्, वायोरिव सुदुष्करम्, चञ्चलं हि मनः कृष्ण, प्रमाथि बलवद्दृढम्, चञ्चलं हि मनः कृष्ण, प्रमाथि बलवद्दृढम्, तस्याहं निग्रहं मन्ये, वायोरिव सुदुष्करम्, तस्याहं निग्रहं मन्ये, वायोरिव सुदुष्करम्, चञ्चलं हि मनः कृष्ण, प्रमाथि बलवद्दृढम्, तस्याहं निग्रहं मन्ये, वायोरिव सुदुष्करम्।